नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। वयनाड देशाय आश्वासः। चूरल्मल मुण्डकै पुनरधिवास पद्धतेः कृते अनुमतिः। पद्धतेः अधीशपत्राय आनुकूलतां प्राकट्य राज्यस्थ मन्त्रिसभामेलनम्। पिणराई वर्यं विरुध्य भाजपा राष्ट्रीय नेतृत्वं मुख्यसचिवस्य सनातनधर्मविरुद्ध परामर्शम् इस्लामिक मतदानं लक्ष्यं वहति इति आक्षेपयति भाजपा। हैन्दवानां धार्मिककार्यं प्रति क्रियमाण प्रस्ताववद् इतरधर्मोपरि अपि वक्तुं स्थैर्यः भवति वा इति शेहसद पूनेवाला परिपृच्छति स्म। नियुक्त राज्यपालत्वं वहितुं राजेन्द्र अर्लेकर अद्य अनन्तपुरीं समागच्छति। नूतनवर्षे अनन्तपुरीमागत राजेन्द्र अर्लेकर श्वः दायित्वं वहिष्यति। केरलस्थ 23तम राज्यपालः भवति राजेन्द्र अर्लेकर। वार्ताः विस्तरेण। पिणराई वर्यं विरुद्ध भाजपा राष्ट्रीय नेतृत्वं मुख्यसचिवस्य सनातनधर्मविरुद्ध परामर्शम् इस्लामिक मतदानं लक्ष्यं वहति इति आक्षेपयति भाजपा। हैन्दवानां धार्मिककार्यं प्रति क्रियमाण प्रस्ताववद् इतरधर्मोपरि अपि वक्तुं स्थैर्यः भवति वा इति शेहसद पूनेवाला परिपृच्छति स्म। केरले वामदक्षिणदलीयाः गुप्तक्रीडां कुर्वन्ति इति च भाजपा आरोपयति। യുക്രൈൻ द्वारा समायोजित वादप्रेषणं स्थगितं। യുക്രൈൻ द्वारा यूरोपियन यूनियन राष्ट्रेभ्यः दीयमान इन्धन वितरणमेव स्थगितं। रष्यातः वायुवितरण संस्थया साकं प्रसंविदा समापनात् पश्चात् भवति एषा स्थितिः। विशदांशान् प्रति യുക്രൈൻ द्वारा संयोजित वादप्रेषणं स्थगितं। യുക്രൈൻ द्वारा यूरोपियन राष्ट्रेभ्यः इन्धनवितरणं रष्या राष्ट्रात् आसीत्। യുക്രൈൻ രാഷ്ട്രമാർഗേ एव एतद् सम्बन्धी रष्यायाः वायुनलिकानां स्थापनं जातं। किन्तु यूरोपियन यूनियन रष्या प्रस्ताविताय समात्परं वायुवितरणं स्थगितम्। अनेन राष्ट्रस्वीमाद्वारा इन्धनप्रेषणम् उक्रेनपि प्रतिरुद्धिताः। യുക്രൈനस्य सहायेन रष्यायाः धनसम्पादनं न अङ्गीकरिष्यति इति तत्रत्य राष्ट्रपतिः व्लाडिमिर् सेलेन्स्की पूर्वमेव वदति स्म। यूरोपियन राष्ट्राणि रष्या राष्ट्रात् व्यापारम् इच्छानुसरणं कुर्वन्ति स्म, किन्तु पश्चात् न्यूनं जातम्। अधुना 10% केवलं रष्या राष्ट्रात् वादग्रहणं स्वीकुर्वन्ति। अन्ताराष्ट्रवार्तादलं जनम्। ईपी जयराजस्य आत्मकथाविवादे डीसी बुक्स संस्थां विरुध्य न्यायादेशः न भविष्यति। छलसम्बन्धी प्रत्यक्षप्रमाणानि इतोपि अपेक्षितानि इति परिशोधनासमित्यङ्गाः व्यक्तयति। डीसी बुक्स संस्थायाः पूर्वप्रकाशनविभागमेधावीं श्रीकुमारम् अपराधीं कृत्वा कोट्टयम् ईस्ट स्थानस्थ रक्षिपुरुषाः एव न्यायविचारणाम् आरब्धा। बहिर्प्रेषित राष्ट्रपति युनसुक यूलं विरुध्य न्यायबन्धनाय घोषणां कृत्वा दक्षिणकोरिया न्यायालयः न्यायप्रशासनं ख्यापयितुं समायोजितप्रक्रमः एव प्रकोपनाय हेतुः समभवत्। विशदांशान् प्रति इम्पीच्मेंट प्रक्रमस्य पश्चात् युनसुक यूल विरुध्य प्रक्रमः आरब्धः अस्ति। तस्य कार्यालयं गृहं च परिशोधनाविधेयम् अभवत्। पश्चात् एव बहिष्करणस्य प्रक्रमः आरब्धः। परम् अडियन्तरावस्था प्रख्यापनस्य अधिकारदुर्विनियोगं विरुध्य प्रक्रमः अपि आरब्धः अस्ति। युनसुक यूल बन्धनं कर्तुं नियमप्रक्रमं स्वीकर्तुं नेतृत्वं दीयमान संयुक्तसंविधानाय अनुमतिः दत्ता अस्ति। जीवपर्यन्तं यावत् कारागारवासः मृत्युदण्डः अपि भवितुं विद्यमान नियमसाधिताः पूर्वतन राष्ट्रपतिना उपरि कृतमस्ति। डिसेम्बर् मासस्य प्रथमसप्ताहे यूनसैनिकभरणं प्रख्यापनं कृतवान् आसीत्। घण्टानाम् आभ्यन्तरे संसत्सभायोगं कृत्वा प्रख्यापनम् इदं तिरस्कृतम् आसीत्। पश्चात् युनसुक यूल विरुध्य इम्पीच् प्रक्रमणम् आरम्भः अभवत्। तेन स्वीयदेशात् बहिर्गमनस्य अपि अनुमतिः त्यक्तम् आसीत्। पूर्वराष्ट्रपति यून विरुध्य गौरवप्रक्रमं प्रचलति इत्येव नूतनाः सूचनाः। वार्तादलं जनम्। हननापराधिनां साकं राजनैतिकनेतॄणां बन्धं विवादं जनयति। अनया घटनया सीपीएम नेतृत्वपक्षाय प्रत्याघातः अपि शक्तम् अभवत्। कोटिसुनेः कृते जयराजस्य आनुकूलताप्रकटनं परम् अपराधेः गृहप्रवेशाय राजनैतिकमुख्यानाम् आगमनं सर्वं सीपीएम दलेभ्यः क्लेशतां जनयति।
नियुक्तराज्यपालत्वं वहितुं राजेन्द्र अर्लेकर अद्य अनन्तपुरीं समागच्छति। नूतनवर्षे अनन्तपुरीमागत राजेन्द्र अर्लेकर श्वः दायित्वं वहिष्यति। केरलस्थ 23तमः राज्यपालः भवति राजेन्द्र अर्लेकर। नूतनराज्यपालं स्वागतीकर्तुम् अनन्तपुरी अपि सिद्धा जाता। विशदांशान् प्रति केरलस्थ 23तम राज्यपालत्वम् आवाहितं राजेन्द्र विश्वनाथः अद्य अनन्तपुरीं प्राप्स्यन्ति। सायंकाले 5:00 एव अनन्तपुरीं प्राप्नोति राजेन्द्र विश्वनाथः। राज्यपालं मुख्यमन्त्री पिणराई विजयन्, स्पीकर AN शमसीर्, इतरनेतारः च मिलित्वा स्वागतीकुर्वन्ति। श्वः प्रातः 10:30 भविष्यति औद्योगिकसत्यप्रतिज्ञा कार्यक्रमः। राजभवन् प्राङ्गणं भवति वेदिका। केरला शीर्षन्यायालयस्य न्यायाधीशस्य सान्निध्यं भविष्यति सत्यवाणी। निर्णायकांशान् प्रति तथा सर्वकारीयनिर्देशेषु च राज्यपालस्य निर्देशग्रहणं प्रेरणादायकमेव। वार्तादलं जनम्। केरले नववत्सरस्य उपहारवत् 20 पथिकयानसम्बन्धी वन्दे भारत आगतम्। 16 पथिकयानसम्बन्धी तिरुवनन्तपुरं कासरगोड वन्दे भारतयानस्य स्थाने एव नूतन सारथेः आगमः। केरलात् वन्दे भारतयानं प्रति यात्रिकानां वर्धनायाः पश्चात् भवति रेल् पक्षात् नूतनयानदानं। कैरलीस्थ जनेभ्यः केन्द्र रेल् पक्षात् नववत्सरोपहारं भवति यानम्। कोच्चि कल्लूर प्रांगणे समायोजित नृत्यकार्यसम्बन्धी आपद्घटनायाः दायित्वम् आरक्षकेभ्यः भवतीति आक्षेपः। सुरक्षाप्रक्रमाणाम् अभावे आसीत् कार्यक्रमस्य समायोजनम्। अनेकस्तरे परिशोधनं कृत्वा अनुमतिं दातव्यमासीत् कार्यक्रमाय, किन्तु एवं न जातम्। स्थितिगतयः प्रतिकूलः अभवत्। आरक्षकानां दायित्वराहित्यमेव आपत्कार्यस्य पृष्ठौ इति इवेण्ट् मैनेजमेण्ट् पक्षात् प्रमुखाः सूचयन्ति। नूतनराज्यपालस्य आगमः भवति अनन्तपुरीं प्रति। वार्ता संस्कृतम् अत्र सम्बध्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05। अधिकवार्तानां दृश्यानां कृते जनम्-tv.com सन्दृश्यतां। शुभं भूयात्।
ഓ ഇവിടെ ഇറങ്ങി കഴിഞ്ഞു